ओ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् श्रीमहागणाधिपतये नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करी सर्वपापहरे देवि महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवि महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदेवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूल सूक्ष्मे महारौद्रे महाशक्तिमहदरे महापरे देवी महालक्ष्मी नमोस्तुते पद्मासनस्थिते दे देवी पर्रह्मस्व रू जगन्माता महालक्ष्मी नमोस्तुते श्वेताम्बर धरे देवी नाना अलंकार दे। दे जगन्माता महालक्ष्मी नमोस्तुते ओम श्री महालक्ष्मी देव्यै नमः ी ह्रीं ह्रीं ग्लौ गणपदये वरवरद सर्वजना

सौभाग्यं देहि मे स्वाहा

पतये वरवरद सर्वजनान्मेव स्वाहा